ओम श्री गणेशाय नमः। अथ श्री आदित्य कवच। ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुभ जगदि छन्दसि कृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टाव परया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायनस्तुवन पठन्नाम यः सूर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अरकः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी पूरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं युक्तं कंचिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षात् वेदमयो देवो रथारूढः समागतः तम दृष्ट्वा सहसोत्थाय दंडवत प्रणवमनुभूय कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामो विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद् वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात्। श्री आदित्याष्टकम् उदयाद्रिमस्तक महामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसन्तुत चरित्रमव्ययं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतिसारपारमरमजरामयं परं रमणीयविग्रहमुदग्रहो रोचिसं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं शुकपक्षतुण्डसदृशाश्वमण्डलम् अचलावरोह परिगीत साहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतितत्त्वगम्यमखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रितभक्तवत्सलमशेषमल्कल्मष शयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनम् अहमन्वहं सुतरगक्षातटवी शतकोटिहालकमलाहाहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनम् इति सौरमष्टकमहुर्मुखे रविं प्रणिपत्य यः पठति भक्तितो नरः स विमुच्यते सकलरोगकल्मषैः सवितुस्समीपमपि सम्यगाप्नुयात्। श्रीसूर्यस्तोत्रं देवा ऊचुः नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः
यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्मरूपते इदं स्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्ना कृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भवता त्वया भ्रमत्या विद्भवमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं संजायते शुचि क्रियते त्वत्करैः स्पर्शा जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्दावन्न संयुग्वी जगदेदत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येस्तानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरुः ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुभ जगदि छन्दसि कृणिरिति बीजं सूर्य इति शक्तिः आदित्येति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टाव परया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायनस्तुवन पठन्नाम यः सूर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुतिपातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी पूरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं युक्तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षात् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणवमनुभूय कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामो विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद् वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् श्री आदित्याष्टकम् उदयाद्रिमस्तक महामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं
दिनरात्रि भेद करमद्भुतं परम सुरवृंद संतुत चरित्रमव्ययम् गद पंकशोणमघोघनाशनम् शरणं गतोऽस्मि रविवंशुमालिनम् श्रुतिसार पारमरमजरामयं परम रमणीय विग्रहमुदग्रहो रोचिसम् गद पंकशोणमघोघनाशनम् शरणं गतोऽस्मि रविवंशुमालिनम् शुकपक्षतुण्ड सदृशाश्वमण्डलम् अचलावरोह परिगीत साहसम् गद पंकशोषणमघोघनाशनम् शरणं गतोऽस्मि रविवंशुमालिनम् श्रुतितत्त्वगम्यमखिलाक्षिगोचरम् जगदेकदीपमुदयास्तरागिणम् गद पंकशोषणमघोघनाशनम् शरणं गतोऽस्मि रविवंशुमालिनम् श्रितभक्तवत्सलमशेषमल्कल्मष शयहेतुमक्षय फलप्रदायिनम् गद पंकशोषणमघोघनाशनम् शरणं गतोऽस्मि रविवंशुमालिनम् अहमन्वहं सुतरगक्ष्यातटवी शतकोटिहालकमलाहाहीधनम् गद पंकशोषणमघोघनाशनम् शरणं गतोऽस्मि रविवंशुमालिनम् इति सौरमष्टकमहुर्मुखे रविम् प्रणिपत्य यः पठति भक्तितो नरः स विमुच्यते सकलरोगकल्मषैः सवितुस्समीपमपि सम्यगाप्नुयात्। श्रीसूर्यस्तोत्रम् देवा ऊचुः नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्मरूपते इदं स्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्या कृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भवता त्वया भ्रमत्याविद्भवमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शा जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्दावन्न संयुग्वी जगदेदत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येस्तानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरुः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदि छन्दसि कृणिरिति बीजं सूर्य इति शक्तिः आदित्येति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयम् तुष्टाव परया भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरैः सदा वन्द्यम् ग्रहेश्च परिवेष्टितम् ध्यायनस्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अरकः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी पूरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते
अयातयामं युक्तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षात् वेदमयो देवो रथारूढः समागतः तम दृष्ट्वा सहसोत्थाय दण्डवत् प्रणवमनुभूय कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामो विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद् वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात्। श्री आदित्याष्टकम् उदयाद्रिमस्तक महामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसन्तुतचरित्रमव्ययं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतिसारपारमरमजरामयं परं रमणीयविग्रहमुदग्रहो रोचिसं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं शुकपक्षतुण्डसदृशाश्वमण्डलम् अचलावरोह परिगीत साहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतितत्त्वगम्यमखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रितभक्तवत्सलमशेषमल्कल्मष शयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनम् अहमन्वहं सुतरगक्षातटवी शतकोटिहालकमलाहाहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनम् इति सौरमष्टकमहुर्मुखे रविं प्रणिपत्य यः पठति भक्तितो नरः स विमुच्यते सकलरोगकल्मषैः सवितुः समीपमपि सम्यगाप्नुयात्। श्रीसूर्यस्तोत्रं देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्मरूपते इदं स्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्या ज्योत्स्ना कृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भवता त्वया भ्रमत्या विद्भवमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शा जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्दावन्न संयुग्वी जगदेदत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येस्तानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्ता मूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः
निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरुः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदि छन्दसि कृणिरिति बीजं सूर्य इति शक्तिः आदित्येति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टाव परया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायनस्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अरकः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी पूरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं युक्तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षात् वेदमयो देवो रथारूढः समागतः तम दृष्ट्वा सहसोत्थाय दण्डवत् प्रणममनुभूय कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामो विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात्। श्री आदित्याष्टकम् उदयाद्रिमस्तक महामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसन्तुतचरित्रमव्ययं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतिसारपारमरमजरामयं परं रमणीयविग्रहमुदग्रहो रोचिसं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं शुकपक्षतुण्डसदृशाश्वमण्डलम् अचलावरोह परिगीत साहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतितत्त्वगम्यमखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रितभक्तवत्सलमशेषमल्कल्मष शयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् अहमन्वहं सुतरगक्षातटवी शतकोटिहालकमलाहाहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् इति सौरमष्टकमहुर्मुखे रविं प्रणिपत्य यः पठति भक्तितो नरः स विमुच्यते सकलरोगकल्मषैः सवितुः समीपमपि सम्यगाप्नुयात्। श्रीसूर्यस्तोत्रं देवा ऊचुः नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः
यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्मरूपते इदं स्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्ना कृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भवता त्वया भ्रमत्याविद्भवमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शा जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्दावन्न संयुग्वी जगदेदत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येस्तानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरुः ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदि छन्दसि कृणिरिति बीजं सूर्य इति शक्तिः आदित्येति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टाव परया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायनस्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी पूरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं युक्तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षात् वेदमयो देवो रथारूढः समागतः तम दृष्ट्वा सहसोत्थाय दण्डवत् प्रणममनुभूय कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामो विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात्। श्री आदित्याष्टकम् उदयाद्रिमस्तक महामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं
दिन रात्रि भेद करमद्भुतं परम सुरवृंद संतुत चरित्रमव्ययं गद पंकशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतिसार पारमरमजरामयं परं रमणीय विग्रहमुदग्रहो रोचिसं गद पंकशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं शुकपक्षतुंड सदृशाश्वमण्डलम् अचलावरोह परिगीत साहसं गद पंकशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतितत्त्वगम्यमखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गद पंकशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रितभक्तवत्सलमशेषमल्कल्मष शयहेतुमक्षय फलप्रदायिनं गद पंकशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं अहमन्वहं सुतरगक्षातटवी शतकोटिहालकमलाहाहि धनं गद पंकशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं इति सौरमष्टकमहुर्मुखे रविं प्रणिपत्य यः पठति भक्तितो नरः स विमुच्यते सकलरोगकल्मषैः सवितुस्समीपमपि सम्यगाप्नुयात्। श्रीसूर्यस्तोत्रं देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्मरूपते इदं स्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरिहेतवे चैव संध्या ज्योत्स्ना कृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भवता त्वया भ्रमत्याविद्भवमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शा जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्दावन्न संयुग्वी जगदेदत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येस्तानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरुः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदि छन्दसि कृणिरिति बीजं सूर्य इति शक्तिः आदित्येति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टाव परया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायनस्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अरकः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी पूरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते
अयातयामं युक्तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षात् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणवमनुभूय कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामो विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात्। श्री आदित्याष्टकम् उदयाद्रिमस्तक महामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसन्तुतचरित्रमव्ययं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतिसारपारमरमजरामयं परं रमणीयविग्रहमुदग्रहो रोचिसं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं शुकपक्षतुण्डसदृशाश्वमण्डलम् अचलावरोह परिगीतसाहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतितत्त्वगम्यमखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रितभक्तवत्सलमशेषमल्कल्मष शयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनम् अहमन्वहं सुतरगक्षातटवी शतकोटिहालकमलाहाहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनम् इति सौरमष्टकमहुर्मुखे रविं प्रणिपत्य यः पठति भक्तितो नरः स विमुच्यते सकलरोगकल्मषैः सवितुस्समीपमपि सम्यगाप्नुयात्। श्रीसूर्यस्तोत्रम् देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धाय मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्मरूपते इदं स्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठाय ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्ना कृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भवता त्वया भ्रमत्या विद्भवमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शा जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्दावन्न संयुग्वी जगदेदत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येस्तानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्ता मूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः
निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरुः। ॐ अस्य श्रीमदादित्यकवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदि छन्दसि कृणिरिति बीजं सूर्य इति शक्तिः आदित्येति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टाव परया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायनस्तुवन पठन्नाम यः सूर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अरकः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी पूरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं युक्तं कंचिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षात् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणममनुभूय कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामो विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात्। श्री आदित्याष्टकम् उदयाद्रिमस्तक महामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसन्तुतचरित्रमव्ययं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतिसारपारमरमजरामयं परं रमणीयविग्रहमुदग्रहो रोचिसं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं शुकपक्षतुण्डसदृशाश्वमण्डलम् अचलावरोह परिगीतसाहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतितत्त्वगम्यमखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रितभक्तवत्सलमशेषमल्कल्मष शयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनम् अहमन्वहं सुतरगक्षातटवी शतकोटिहालकमलाहाहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनम् इति सौरमष्टकमहुर्मुखे रविं प्रणिपत्य यः पठति भक्तितो नरः स विमुच्यते सकलरोगकल्मषैः सवितुः समीपमपि सम्यगाप्नुयात्। श्रीसूर्यस्तोत्रम् देवा ऊचुः नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः
यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्मरूपते इदं स्तोत्रवरं रम्यं स्तोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्ना कृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भवता त्वया भ्रमत्याविद्भवमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शा जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्दावन्न संयुग्वी जगदेदत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येस्तानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरुः ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदि छन्दसि कृणिरिति बीजं सूर्य इति शक्तिः आदित्येति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टाव परया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायनस्तुवन् पठन्नाम यः सूर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुतिपातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी पूरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं युक्तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षात् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणवमनुभूय कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामो विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद् वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् श्री आदित्याष्टकम् उदयाद्रिमस्तक महामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं
दिनरात्रि भेद करमद्भुतं परं सुरवृंद संतुत चरित्रमव्ययं गदपङ्कशोणमगनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतिसार पारमरमजरामयं परं रमणीय विग्रहमुदग्रहो रोचिसं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं शुकपक्षतुण्डसदृशाश्वमण्डलम् अचलावरोह परिगीत साहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतितत्त्वगम्यमखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रितभक्तवत्सलमशेषमल्कल्मष शयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनम् अहमन्वहं सुतरगक्ष्यातटवी शतकोटिहालकमलाहाहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनम् इति सौरमष्टकमहुर्मुखे रविं प्रणिपत्य यः पठति भक्तितो नरः स विमुच्यते सकलरोगकल्मषैः सवितुस्समीपमपि सम्यगाप्नुयात्। श्रीसूर्यस्तोत्रं देवा ऊचुः नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्मरूपते इदं स्तोत्रवरं रम्यं स्तोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भवता त्वया भ्रमत्याविद्भवमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शा जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्दावन्न संयुग्वी जगदेदत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येस्तानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरुः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदि छन्दसि कृणिरिति बीजं सूर्य इति शक्तिः आदित्येति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टाव परया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायनस्तुवन् पठन्नाम यः सूर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अरकः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी पूरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते
अयातयामं युक्तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षात् वेदमयो देवो रथारूढः समागतः तम दृष्ट्वा सहसोत्थाय दण्डवत् प्रणवमनुभूय कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामो विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद् वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात्। श्री आदित्याष्टकम् उदयाद्रिमस्तक महामणिं लसत् कमलाकरैकसुहृदं महोजसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं तिमिरापहारनिरतं निरामयं निजरागरञ्जितजगत्त्रयं विभुं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनं दिनरात्रिभेदकरमद्भुतं परं सुरवृन्दसन्तुतचरित्रमव्ययं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतिसारपारमरमजरामयं परं रमणीयविग्रहमुदग्रहो रोचिसं गदपङ्कशोणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं शुकपक्षतुण्डसदृशाश्वमण्डलम् अचलावरोह परिगीत साहसं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रुतितत्त्वगम्यमखिलाक्षिगोचरं जगदेकदीपमुदयास्तरागिणं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविवंशुमालिनं श्रितभक्तवत्सलमशेषमल्कल्मष शयहेतुमक्षयफलप्रदायिनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् अहमन्वहं सुतरगक्षातटवी शतकोटिहालकमलाहाहीधनं गदपङ्कशोषणमघोघनाशनं शरणं गतोऽस्मि रविमंशुमालिनम् इति सौरमष्टकमहुर्मुखे रविं प्रणिपत्य यः पठति भक्तितो नरः स विमुच्यते सकलरोगकल्मषैः सवितुः समीपमपि सम्यगाप्नुयात्। श्रीसूर्यस्तोत्रं देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानैकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्मरूपते इदं स्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्या ज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भवता त्वया भ्रमत्याविद्भवमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करैः स्पर्शा जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्दावन्न संयुग्वी जगदेदत्त्वदंशुभिः ऋचस्ते सकलाह्येता यजुष्येस्तानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्ता मूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः
निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसेद स्वेच्छया रूपं स्वतेजः शमनं कुरुः।